శ్రీ ఆంజనేయ మంగళాష్టకం ఎంతో శక్తివంతమైనది గౌరీ శివాయువరాయ ఆ కే అగ్ని పంచక చాతాయ ఆంజనేయాయ మంగళం वैशाखमासे कृष्णाय दशमान्यमन्दावासरे पूर्वापाद्र प्रभुताय आञ्जनेयाय मङ्गलम् पञ्चनाय भीमाय कालनेमि कौण्डिन्या गोत्र जाताय आञ्जनेयाय मङ्गलम् सुवर्चलाकलत्राय चतुर्भुजाधरायञ्च रुष्टारूढाय वीराय आञ्जनेयाय मङ्गळम् दिव्या मङ्गलदेहाय पीताम्बरदरायञ्च तप्तकाञ्चनपूर्णाय आञ्जनेयाय मङ्गलम् करुणारसवर्णाय पलापप्रियां च आञ्जनेयाय मङ्गलम् भक्तारक्षणशिलाय जानकीशोकाहरिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम् आञ्जनेयाय रं पावन गन्धमादनवासिने सर्वलोकैकानादाय आञ्जनेयाय मङ्गलं रं पावन गन्धमादनवासिने सर्वलोकैकानादाय आञ्जनेयाय